श्रीगुरुभ्यो नमः। वैषम्यनैर्घृण्ये न सापेक्षत्वात् तथा हि दर्शयति। अस्मिन् अधिकरणे परमात्मनः वैषम्यं नैर्घृण्यञ्च आपाद्य जगत्कारणत्वस्य प्रतिषेधं कृत्वा तस्य समाधानम् उच्यते। अत्र वैषम्यं भवति परमात्मनः एकरूपस्य जगत्कारणत्वं यद्युच्येत तर्हि विषमा सृष्टिः कथं जायते इत्येवम्। अस्य उत्तरम् अस्माकं तु प्रसिद्धमेव कर्मानुसारेणैव इति। तत् निरूपणीयं खलु। विशिष्य एवं पक्षपातित्वं कथं वारणीयम् इति तु विषयस्तु प्रसिद्धः, परन्तु तन्निरूपणाय इदम् अधिकरणम् इत्येव। पुनश्च जगज्जन्मादिहेतुत्वम् ईश्वरस्य आक्षिप्यते स्थूणानिखननन्यायेन प्रतिज्ञातार्थस्य दृढीकरणाय। स्थूणानिखननन्यायेन इति ज्ञायते खलु। स्थाणुः स्तम्भः, तस्य सकृत् तत्र गर्ते स्थापनमात्रेण तत् दृढो न भवति सः, किन्तु किञ्चिदेवं चलनं विचालनं कृत्वा अनन्तरं निखननं कृत्वा तत्रैव ईषद् विचालनं कृत्वा स्थाप्यते, तदा सः दृढो भवति, दृढस्तिष्ठति इति। तद्वत् पुनः पुनः तर्कनिमित्तान् आक्षेपान् उद्भाव्य तत्परिहारं कृत्वा परमात्मनः जगत्कारणत्वं दृढीक्रियते। न ईश्वरो जगतः कारणम् उपपद्यते। कुतः? वैषम्यनैर्घृण्यप्रसङ्गात्। वैषम्यं नैर्घृण्यं, वैषम्यं नाम पक्षपातः, नैर्घृण्यं नाम निर्दयत्वं। घृणा इत्यस्य दया इत्यर्थः, दया। निर्घृणत्वं निर्दयत्वं स्यात्। कथं निरूप्यते? कांश्चित् अत्यन्तसुखभाजः करोति देवादीन्, कांश्चित् अत्यन्तदुःखभाजः पश्वादीन्, कांश्चिन् मध्यमभोगभाजः मनुष्यादीन् इत्येवं विषमां सृष्टिं निर्मिमाणस्य ईश्वरस्य पृथग्जनस्य इव रागद्वेषोपपत्तेः श्रुतिस्मृत्यवधारित स्वच्छत्वादि ईश्वरस्वभावविशेष स्वभावविलोपः प्रसज्येत। ईश्वरस्य स्वच्छत्वादयः अपेक्ष्यन्ते। स्वच्छत्वादयः अत्र रागद्वेषादिराहित्यम्। अस्तु, रागद्वेषादिमान् एव ईश्वरो भवतु इति न वक्तुं शक्यते। कांश्चित् सुखभाजः करोति, कांश्चित् दुःखभाजः करोति, स्वेच्छया एवं करोति इत्युक्ते अवश्यं यान् सुखभाजः करोति तेषु अस्य रागो वर्तते इति निरूपणीयं, यान् दुःखभाजः करोति तेषु द्वेषो वर्तते इति वक्तव्यं। तर्हि रागद्वेषादिमान् एव ईश्वरः सिद्ध्येत् इत्युक्ते अस्तु रागद्वेषादिमान् एव भवतु इति न कल्पयितुं शक्यते। रागद्वेषादिमतः ईश्वरत्वं न भवति। किमर्थं? रागद्वेषादिमत्वे अङ्गीक्रियमाणे कुतो रागः कुतो द्वेषः इति वक्तव्यं। कस्यापि रागद्वेषः रागो वा द्वेषो वा न स्वाभाविकः। कस्यापि प्राणिनः रागो वर्तते इत्युक्ते न स्वाभाविकः रागः, द्वेषोपि न स्वाभाविकः भवति। स्वभावतः रागः एवं कस्यापि न भवति। किमर्थं वदामि? रागद्वेषादिमत्वम् ईश्वरत्वभञ्जकं कथमिति निरूपणीयम्। तर्हि रागो वर्तते इत्युक्ते इष्टसाधनता ज्ञानं वर्तते इत्यर्थः, द्वेषो वर्तते इत्युक्ते द्विष्टसाधनता ज्ञानं वर्तते इत्यर्थः। एवञ्च इष्टसाधनता ज्ञानेन रागः इति खलु वक्तव्यं। तर्हि इष्टम् अस्य किञ्चित् इतः परम् इष्टत्वं कदा भवति कस्यचित् पदार्थस्य? एतावत्पर्यन्तं न सिद्धं चेत् तदिष्टं, सिद्धेनेच्छा। तर्हि क्वचित् इच्छा जायते, तर्हि तद् असिद्धं किञ्चित् अस्ति इत्यर्थः। तर्हि असिद्धम् इतोपि प्राप्तव्यमस्ति, तेन किञ्चित् सुखं तेन प्राप्तव्यमस्ति इत्येवम् अन्ततो गत्वा स एव स्वयम् आप्तकामो न इति भवति। आप्तकामो न इति भविष्यति। तर्हि यद् न तस्य तेन न आप्तं तस्मिन् विषये तस्य स्वातन्त्र्यं नास्ति इति आयाति। आप्तकामो न इत्युक्ते श्रुतिभङ्गः इति तदन्यत्। अवाप्तसमस्तकामत्वं नित्यतृप्तत्वं भज्येत तदन्यत्। मया ततोपि अग्रे गम्यते।
एवम् आप्तकामो न भवति इत्युक्ते भवतु आप्तकामो मास्तु आप्तकामत्वश्रुतिः अर्थवादः इत्युच्यताम् इत्युक्ते तदपि न अन्ततो गत्वा ईश्वरत्वं नाम किं सकलनियामकत्वं वक्तव्यं नियमनं तु स्व अधीने खलु नियमनं भवति यः विषयः तेन अद्यावधि न प्राप्तः तत्र सः तदधीनो न इति आयाति एवञ्च तदनधीनापि अनेके विषयाः सन्ति इति आयाति तर्हि तन्निरूपितम् ईश्वरत्वं तस्य न भवति इति कृत्वा ईश्वरत्वभङ्गः तावद्दूरं गन्तव्यम् सर्वज्ञत्वं भवतु सर्वज्ञत्वे सत्यपि सर्वशक्तिमत्वं न स्यादिति भविष्यति सर्वं जानाति परन्तु तदा प्राप्तुं तेन शक्तिस्तु रागादिमत्वे सर्वज्ञः कथमिति वा तत्र साक्षात् विरोधस्तु न स्यात् रागो वर्तते न रागो वर्तते इति एतावता सर्वज्ञत्वभङ्गः साक्षात् वक्तुं न शक्यते सर्वज्ञत्वभङ्गो न वक्तुं शक्यते परन्तु सर्वशक्तित्वं नाम एतावत्पर्यन्तं प्राप्तं किमर्थम् अप्राप्तं सर्वशक्तिरस्ति खलु इत्युक्ते सामग्रीसमवधानं न जातमिति वक्तव्यं सामग्रीसमवधानम् एतावत्पर्यन्तं कुतो न जातं पश्यन्तु सर्वशक्तिमत्वेनापि कथम् ईश्वरत्वभङ्गः सर्वशक्तिमत्वमस्ति एतावत्पर्यन्तं न प्राप्तमित्येव खलु इतः परं प्राप्स्यति तर्हि सर्वशक्तिमत्वभङ्गो भवति वा इत्युक्ते भवति सर्वशक्तिमत्वभङ्गो भवति सर्वाशक्तिर्नास्ति इत्यर्थः कथमिति पश्यतु अस्माकं विषये कथं भवति अस्माकम् अनेकाः योग्यताः भवन्ति इदानीं शास्त्राध्ययने शक्तिरस्ति परन्तु शास्त्राध्ययनम् एतावत्पर्यन्तं पूर्वं जातं वा न जातम् इदानीमेव जायमानमस्ति कुतः एतावत्पर्यन्तं न जातं तत्र गुरुलाभादिकं नासीत् सामग्रीसमवधानं नास्ति इत्यर्थः सामग्रीसमवधानं नासीत् इति कुतो नासीत् सामग्रीसङ्कलने प्रतिबन्धकमासीत् तद् न निवृत्तं सामग्रीसङ्कलने प्रतिबन्धकं स्वयं कुतो न निवर्तते शक्तिरस्ति खलु तत्र तदेव कञ्चित् प्रतिबन्धं सः अनुभवति कदाचित् इत्युक्ते तदंशे बाल्ये गुरुलाभो जातश्चेत् भवति वा न भवति खलु बुद्धिक्लेशो भवति कञ्चित् प्रतिबन्धं सः येन केनापि रूपेण अनुभवति इत्युक्ते सर्वशक्तिमान् नास्ति इत्येव खलु अर्थः तर्हि ईश्वरः सर्वशक्तिमान् सन् तेन अनवाप्तम् अवाप्तुं कुतो न प्रभवति स्म तावत्पर्यन्तं सामग्रीसङ्ग्रहणं न जातम् इति कुतो न जातं सर्वशक्तिः खलु सः तस्मात् सामग्री प्रतिबन्धः आसीत् इत्युक्ते सर्वशक्तिमत्वभङ्गः इत्येवं सर्वशक्तिमत्वम् अनादाय ईश्वरत्वं निरूपयितुं न शक्यते तस्मात् ईश्वरत्वभङ्गः इति तावद्दूरं गत्वा आक्षेपः पर्यवस्यति अन्यथा रागद्वेषादिमान् स्यात् इत्युक्ते वक्तुं शक्यते रागद्वेषादिरहितत्वश्रुतिकोपः इति वक्तुं शक्यते परन्तु युक्तिकोपो वक्तव्यश्चेत् जगत्कारणत्वं न स्यात् इति आक्षेपः क्रियते खलु तत्र कश्चित् चिन्तयेत् रागद्वेषादिमान् एव भवतु जगत्कारणमपि भवतु रागद्वेषादिमानपि भवतु कोत्र सामानाधिकरण्यं नास्ति इति कुतः इति पृष्टे एवं निरूपणीयम् रागादिदोषमान् यः सः सर्वज्ञः इति न भवति अहं इदानीं वयं तु रागद्वेषप्रतिबन्धः तर्हि सर्वज्ञाः न तदस्तु तद् व्याप्तिमात्रं तत्र प्रयोज्यप्रयोजकभावकः वयं तु रागद्वेषादिमन्तः सर्वज्ञाश्च न रागद्वेषादिमत्वमेव सर्वज्ञत्व अभावे प्रयोजकमिति न भवति सामानाधिकरणेन अस्ति तावदेव प्रयोज्यप्रयोजकभावस्तु न निरूपयितुं शक्यते निरूपयितुं शक्यते चेत् स्वीकुर्मः आलोचयतु पुनः आलोचयतु न ज्ञायते मया कदाचित् कयाचित् रीत्या निरूपयितुं शक्यता तदपि आलोचनीयम् अस्तु अग्रे एवञ्च कांश्चित् अत्यन्तसुखभाजः करोति देवादीन् कांश्चित् अत्यन्तदुःखभाजः पश्वादीन् मध्यमभोगभाजः मनुष्यादीन् इत्येवं विषमां सृष्टिं निर्मिमाणस्य ईश्वरस्य पृथग्जनस्य इव रागद्वेषोपपत्तेः पृथग्जनः सामान्यजनः इति साधारणजनाः यथा रागद्वेषादिमन्तः तथा भविष्यति इति कृत्वा श्रुतिस्मृति अवधारित
स्वच्छत्वादि ईश्वरस्वभाव विलोपः प्रसज्येत तथा खलजनैरपि जुगुप्सितं निर्घृणत्वम् अतिक्रूरत्वं निर्दयत्वम् इति मया उक्तं खलु अतिक्रूरत्वं तदपि परमात्मनि आपद्येत कथम् इत्युक्ते दुःखयोगविधानात् सर्वप्रजोपसंहाराच्च केषाञ्चित् विषये अकस्मात् निष्कारणमेव दुःखान् दास्यति ददाति केषुचित् दुःखान् दास्यति इति एकविधं क्रूरत्वम् अन्यच्च सर्वान् युगपत् संहरति प्रलयकाले इति अन्यत् क्रूरत्वं सर्वप्रजोपसंहाराच्च प्रसज्येत तस्मात् वैषम्य दुष्टजनैरपि जुगुप्सितं कार्यं दुष्टजनाः अपि तत्र तेषां प्रतिकूलाः ये भवन्ति तेषु खलु दौष्ट्यं कुर्वन्ति न तु अकस्मात् मार्गे गच्छतः विषये न दुःखम् उत्पादयन्ति परमात्मा तु तथैव करोति मया भक्तेष्वपि महद्दुःखं ददाति इति क्रूरता खलु इयं स तु अनुकूलेषु तत्र आनुकूल्यं करोति खलजनाः दुष्टाः अपि लोके तदपि नास्ति इति खलजनजुगुप्सितम् इति विशेषणं दत्तम् एवं प्राप्ते ब्रूमः वैषम्यनैर्घृण्ये न ईश्वरस्य प्रसज्येते कस्मात् सापेक्षत्वात् यदि हि निरपेक्षः केवलः ईश्वरः विषमां सृष्टिं निर्मिमीते स्यादाम् एतौ दोषौ वैषम्यं नैर्घृण्यञ्च न तु निरपेक्षस्य निर्मातृत्वमस्ति सापेक्षो हि ईश्वरः विषमां सृष्टिं निर्मिमीते किमपेक्षते इति चेत् धर्माधर्मौ अपेक्षते इति वदामः प्राणिनां धर्माधर्मौ अपेक्ष्येते इति ईश्वरः अपेक्षते ईश्वरेण अपेक्ष्येते इदानीं द्वितीया धर्माधर्मौ अपेक्षते ईश्वरः इति वदामः अतः सृज्यमानप्राणिधर्माधर्मात् अपेक्षा विषमा सृष्टिः इति न अयम् ईश्वरस्य अपराधः अतः ईश्वरस्य अपराधो नास्ति ईश्वरस्तु पर्जन्यवत् द्रष्टव्यः कश्चन दृष्टान्तः दीयते पर्जन्यवल्लक्षणप्रवृत्तिः इति वैयाकरणाः अपि वदन्ति ईश्वरस्तु पर्जन्यवत् द्रष्टव्यः पर्जन्यः मेघः यथा हि पर्जन्यः व्रीहियवादिसृष्टौ साधारणं कारणं भवति व्रीहियवादिवैषम्ये तु तत्तद्बीजान्येव असाधारणकारणानि बीजगतान्येव असाधारणानि सामर्थ्यानि कारणानि भवन्ति व्रीहिबीजात् व्रीह्यङ्कुरम् उत्पद्यते यवबीजात् यवाङ्कुरम् इत्यत्र ईश्वरः न नियामकः तत्र विद्यमानम् असाधारणं सामर्थ्यमेव नियामकम् एवम् ईश्वरः देवमनुष्यादिसृष्टौ साधारणं कारणं भवति देवमनुष्यादिवैषम्ये तु तत्तज्जीवगतान्येव असाधारणानि कर्माणि कारणानि भवन्ति एवम् ईश्वरः ईश्वरः सापेक्षत्वात् न वैषम्यनैर्घृण्याभ्यां दुष्यति जातम् अत्र अंशद्वयम् एवं न अयं विषयस्तु न सर्वैः ज्ञायते पामरैरपि अत्यन्तप्राकृतजनैरपि अयं विषयः ज्ञायते तेषां बुद्धौ अन्तः अस्ति एव तत्र तस्य इदं न जानाति इति कोऽपि नास्ति सामान्यजनान् पृच्छतु कुतः एवम् ईश्वरभक्तः पृच्छतां त्वम् अत्यन्तं भक्तोऽसि कथं तव एवं दुःखं तन् ममैव पापम् इति वदति एवम् अत्र इदम् अस्ति अन्यसापेक्षत्वम् इत्युच्यते चेत् अन्यसापेक्षा एव सृष्टिः इति इदानीम् उच्यते पूर्वेण विरोधो न भवति वा इत्युक्ते असहायः ईश्वरः सृजति इत्युक्तं मया एव उक्तं तत्रैव उक्तम् असहाय अत्यन्तभिन्नम् अपेक्ष्यते इति नास्ति अपि च तत्र असहायत्वं तत्र किं भवति कर्तुः स्वातन्त्र्यं भज्येत इति न प्रष्टव्यम् अन्ततो गत्वा इदं सर्वं भिन्नमित्येव स्वीक्रियतां स्वापेक्षया अत्यन्तभिन्नं स्वीकृत्य सृजति इत्युच्यते चेदपि वस्तुगत्या अत्यन्तभिन्नं न सर्वस्य अस्य
प्राणिकर्मादृष्टस्यापि अन्ततो गत्वा स्वाभिन्नमायाकार्यत्वात् तत् तिष्ठतु तथा नास्ति इति मन्यतां नैयायिकादिमते पृच्छतां नैयायिकः प्रष्टव्यः ईश्वरस्य स्वातन्त्र्यं न स्यात् इति पृष्टः नैयायिकः किं ब्रूयात् न भवति स्वातन्त्र्यं नाम कुलालः घटसृष्टौ स्वतन्त्रः किं सः दण्डचक्रादीन् आदाय सृजति चेदपि स्वतन्त्रः खलु तर्हि अन्येषां कारकाणां स्वेच्छया प्रयोक्ता सः भवति तावन्मात्रेण तस्य स्वातन्त्र्यं निरूपितं स्वतन्त्रः कर्ता इत्यत्र इतरकारकप्रयोक्तृत्वे तस्य सामर्थ्यं स्वकीयं वर्तते कारकाणि न स्वयं व्यापारवन्ति न भवन्ति स्वयमेव तानि कारकाणि व्यापारवन्ति न भवन्ति इति किन्तु केनचित् चेतनेन प्रयोक्तव्यं सः चेतनः तत्र स्वतन्त्र इत्युच्यते एवञ्च तदादाय अन्यदादाय सृजति इत्येतावता स्वातन्त्र्यभङ्गः इति तु नास्ति अत एव ईश्वरोऽपि घटकर्ता कुलालोऽपि घटकर्ता तथापि कुलालः स्वतन्त्र इत्येव उच्यते लोके सोऽपि कर्ता तत् किं भवति तमपि धर्म तत् किं तदीयधर्माधर्मौ आदाय तं नियमयति ईश्वरः इति कृत्वा तस्य सकलकारकप्रयोक्तृत्वम् इति यदस्ति तन्निष्ठं तदपि कदाचित् ईश्वराधीनं भवति तदत्र क्लेशो नास्ति तदस्तु मया तन्नोक्तं घटनिरूपितं कर्तृत्वम् ईश्वरस्यापि अस्ति एतत् कुलालद्वारा इति न घटनिरूपितं कर्तृत्वम् ईश्वरस्य साक्षात् वक्तव्यं कुलालस्यापि साक्षात् वक्तव्यं कुलालद्वारापि कर्तृत्वं वक्तव्यम् ईश्वरस्य द्वेधा कर्तृत्वम् ईश्वरस्य साधारणकारणत्वं कर्तृत्वं नाम साक्षात् घटनिरूपितं कर्तृत्वमेव तत् ईश्वरस्य कृतिरपि घटं प्रति कारणम् इत्येव अर्थः सन्देहो मास्तु ईश्वरस्य कृतिरपि घटं प्रति साक्षात् कारणं कुलालद्वारापि कारणं कुलालद्वारा इत्यस्य कोऽर्थः कुलालकृतिरपि जन्या इति कृत्वा तं प्रति तन्निरूपितमपि जनकत्वम् ईश्वरस्य वर्तते इति कृत्वा तदुच्यते अस्ति तदस्ति एवञ्च मया किमर्थम् उक्तम् ईश्वरोऽपि तत्र कर्ता इति कृत्वा अयं स्वतन्त्रो न इति नागच्छति अयमपि स्वतन्त्रः अयं स्वतन्त्रो न इति कदाचित् कुतः अस्माभिरुच्यते तस्य सकलकारकप्रयोजनाय नाम तत् प्रवर्तनाय या कृतिः तस्मिन् उत्पत्तव्या सा ईश्वरजन्या इति कृत्वा कदाचित् तत्र घटनिर्माणाय अपेक्षितम् अदृष्टं तस्य नास्ति सः तदानीम् आरम्भवान् अपि न परिसमापयेत् तत् स्यात् तावदेव एवञ्च एतादृशसापेक्षत्वमात्रेण कर्तुः स्वातन्त्र्यहानिर्न भवति इति एकः विषयः अन्यः विषयः वक्तव्यः अस्ति कः इत्युक्ते इदानीं धर्माधर्मौ आनीतौ धर्माधर्मसापेक्षः ईश्वरः जगत् सृजति इत्युक्तम् अन्यथा वैचित्र्यं न स्यात् कुतः ईश्वरस्य अविचित्रत्वात् अविचित्रेण कारणेन विचित्रं कार्यं न जायते इति एका व्याप्तिः तर्हि ईश्वरस्य अविचित्रत्वात् ईश्वरीयमायायाः अपि अन्ततो गत्वा अविचित्रत्वात् तर्हि किं कर्तव्यं तत्तत् प्राणिनां वैषम्यं यदस्ति तत्तत् प्राणिषु विद्यमानं यद्वैषम्यं तस्य कारणं तस्यैव अदृष्टम् इति वक्तव्यं तस्यैव अदृष्टम् इति वक्तव्यम् इदम् अदृष्टम् इदानीं तदपि साधारणकारणं खलु अदृष्टमपि साधारणकारणम् इत्येव न्यायग्रन्थेषु पठ्यते अदृष्टं साधारणकारणं तर्हि ईश्वरस्तु साधारणकारणम् इति कृत्वा किञ्चित् असाधारणेन कारणेन भवितव्यं किं तद् अदृष्टम् इत्युक्तं तदपि साधारणकारणं किल इत्युक्ते न तथा न अदृष्टं साधारणकारणम् इति नैयायिकानां प्रवादस्तु केन अभिप्रायेण अदृष्टत्वेन रूपेण साधारणकारणमिति तत्तदृष्टत्वेन रूपेण अदृष्टस्य असाधारणकारणत्वमेव इत्यपि अवगन्तव्यम् एवञ्च इदानीं तत्तदृष्टमादाय तं प्राणिनं सुखिनं वा दुःखिनं वा करोति इत्युच्यमाने अविचित्रकारणं अविचित्रमेव कारणम् अपेक्ष्य ईश्वरः सृजति विचित्रमेव कारणं स्वीकृत्य विचित्रां सृष्टिं निर्मिमीते स्वयम् अविचित्रोऽपि
विचित्रमेव तत्तत् प्राणिषु असाधारणं किं तत् तत्तददृष्टं तत्तददृष्टत्वेन रूपेण तस्य साधारणकारणत्वं नास्ति अतः दोषो नास्ति मायायाः विचित्रत्वं नाम तत्तत् प्राणिषु कश्चित् विशेषः इति नास्ति अस्ति विशेषः इति वक्तव्यं चेदपि माया भवती यथा प्रवर्तते तथा मयि न प्रवर्तते इत्युक्ते किं कारणं मम अदृष्टमेव पुनः अदृष्टविशिष्टा सा तथा मयि अन्यत् कार्यं करोति भवती अन्यत् कार्यं करोति इति वक्तव्यम् एवञ्च अन्ततो गत्वा अदृष्टे एव पर्यवसानं वक्तव्यम् इदानीम् अन्या शङ्का अपि कर्तुं शक्यते प्राणिविषये एव इदं वैषम्यं कुतः पृच्छ्यते घटपटादिसृष्टौ अपि वैषम्यं प्रष्टव्यं घटपटादिविचित्रजगत् सृष्टित्वं कथं तदेव तर्हि तदेव घटपटादिसृष्टौ यद् वैचित्र्यं नाम जडप्रपञ्चसृष्टौ यद् वैचित्र्यं तत्र किं कारणम् इति पृष्टे तत् पृथक् न निरूपणीयं यतः मम पीडा काचन केनचित् कस्यचित् विषयस्य सकाशात् मम पीडा जायते चेत् मम दुरितानुसारेणैव सः पदार्थः सृष्टो वर्तते इति न अन्यद् भवति तावदेव एवञ्च प्राणिषु यत् तत्तददृष्टं वर्तते तद्वैचित्र्ये निरूपिते अन्यत् सर्वं निरूपितमेव भवति इति कृत्वा तावन्मात्रं निरूपितम् इति एतावन् अंशः ज्ञातव्यः सूत्रं योजितं वैषम्यनैर्घृण्ये न सापेक्षत्वात् एतावत्पर्यन्तं जातं तथा हि दर्शयति इत्यस्य व्याख्यानम् इतः परं तथा हि दर्शयति श्रुतिः एष ह्येव साधुकर्म कारयति तं यमेभ्यो लोकेभ्य उन्निनीशते एष उ एव असाधुकर्म कारयति तं यम् अधो निनीशते इति अत्र इयं श्रुतिः एका उदाहृता कौशीतकी श्रुतिः अत्रापि किञ्चित् विचारणीयम् अस्याः श्रुतेरर्थः कः धर्माधर्मसापेक्ष एव ईश्वरः जगत् सृजति तत्र काचन श्रुतिरपेक्षते तदर्थम् इदम् उदाहृतम् ईश्वरः प्राणिनां धर्माधर्मौ अपेक्षैव तान् सुखभाजो वा दुःखभाजो वा करोति कथं श्रुतिवाक्यात् ज्ञायते एष ह्येव साधुकर्म कारयति एषः ईश्वरः एव साधुकर्म कारयति तं यम् एभ्यो लोकेभ्यो उन्निनीशते अस्मात् लोकात् उत्कर्षं प्रापयितुम् इच्छति यस्य उत्कर्षं प्रापयितुम् इच्छति तं कथम् एवमेव उत्कर्षं न प्रापयति किन्तु साधुकर्म कारयन् ईश्वरः उत्कर्षं प्रापयति साधुकर्म कारयति उत्कर्षं प्रापयति एवं यस्य अपकर्षं प्रापयितुम् ईश्वरः इच्छति तं साक्षादेव अपकर्षं न प्रापयति किन्तु असाधुकर्म कारयति एष उ असाधुकर्म कारयति एष उ एव असाधुकर्म कारयति तं यम् अधो निनीशते यम् अधो निनीशते निकृष्टं कर्तुम् इच्छति तम् असाधुकर्म कारयति सम्यक् जातं वा नेतुमिच्छति निनीशते नाम निनीशा नेतुमिच्छा एवञ्च इदं वाक्यम् उदाहृतं परन्तु किं भवति इदानीम् एतद्वाक्यं दृष्ट्वा पुनः ईश्वरस्य पक्षपातित्वमेव आपादितम् इति शङ्का भवति यथा कश्चित् लौकिकः पुरुषः अधिकारी कञ्चित् उन्नते पदे आनेतुम् इच्छति सः पूर्वमेव इच्छति अयम् उपरि आनेतव्यः इति तस्मिन् प्रीतिवशात् तदनुकूलं कर्म कारयित्वा तम् अनुसारेण उपरि नयति एवं यः करोति सः सज्जनः इत्यपि उच्येत परन्तु स एव अन्यम् अधस्तात् पातयितुम् इच्छति तं दुष्कर्मणि तं नियुञ्जानः तस्य फलं दत्वा तम् अधस्तात् पातयति इति लौकिकप्रभुः यथा तद्वदेव अयमपि परमात्मा वर्तते इति पुराणे वर्तते तथापि तत्रापि अस्ति तदनुसारेण कथाः अपि भवन्ति तत्र
ईषदर्थवादस्वभावत्वमस्ति। झटित्येव शिक्षितुं प्रभावो नास्ति ईश्वरस्य, अतः प्रह्लादस्य तथा अपराधान् तथा करोति तथा कारयति। अर्थवाद एव अस्याः श्रुतेरपि अयमर्थो नास्ति, अयमर्थो नास्ति। तथा उच्यते चेत् पक्षपाती एव भवता ईश्वरः अङ्गीकृतः स्यात्, परन्तु उपन्यासे तथैव उच्यते। कुतः उच्यते इत्युक्ते जनानां तु पक्षपाती एव ईश्वरः अपेक्ष्यते, नास्ति वा? मया बहूनि दुष्कर्माणि कृतानि, न त्वया न मन्तव्यं तत् इत्येव खलु। अहरः पापानि क्रियन्ते, न क्षमस्व, न तद् न पर्यालोचनीयं। किञ्चित् पुण्यं कृतं चेत् तदादाय मम सद्गतिः क्रियताम् इति खलु प्रार्थना भवति। पक्षपाती एव अपेक्षते। सः अपक्षपाती इत्युक्ते भक्तिरपि नश्येत्, भक्तिरपि नश्येत्। तस्मात् पुराणानां तादृशी भाषा भवति, विवेचकानां तु तन्न युज्यते, पक्षपाती न भवति इत्येव सत्यम् अवगन्तव्यम्। अन्यथापि पुनः भक्तिर्नश्येत्। कुतः बहुधा प्रार्थयमानोपि अहं पुनः दुःखी एव अस्मि इत्युक्ते भक्तिर्नश्यति। तदानीमपि भक्तिर्न नश्येत् चेत् किं कर्तव्यं? तत्त्वं ज्ञातव्यमेव। एवं च श्रुत्यर्थः कीदृशः वक्तव्यः? अत्र एवम् इयं श्रुतिः केनाभिप्रायेण उदाहृता इत्युक्ते सः सर्वशक्तिः परमेश्वरः यम् एभ्यो लोकेभ्यो उन्निनीषते सः उन्नेतुमिच्छति चेत्, यदि उन्नेतुमिच्छति तर्हि एवमेव उन्नीयताम्। एवं खलु? अहं भवन्तम् अग्रे उन्नेतुमिच्छामि, मम तत्र सामर्थ्यमपि अस्ति, एवमेव अहम् उन्नेष्यामि। तत्र साधुकर्म कारयति इति किमर्थं? साधुकर्म कारयति इति किमर्थं? कर्मणि योजयति इति किमर्थं? व्यर्थं खलु? तत् व्यर्थं सत् किं ज्ञापयति इत्युक्ते कर्म विना तत्र फलं दातुं न शक्नोति भगवानपि इति। कर्मरहितस्य फलं दातुं भगवानपि न शक्नोति इत्यर्थं गमयति। तदर्थम् इदं वाक्यम् उदाहृतम्। एष हि ईश्वरकल्पनम् अनावश्यकम् इत्यस्य अन्यदुत्तरं। यतः कस्य कीदृशं कर्म कदा फलदायकम् इत्यस्य स्वयमेव निर्णेतुम् अशक्यत्वात्। सत्यं भोः, कर्मणः असाधारणकारणत्वम् अस्ति एव। त्वदीय उत्कर्षं प्रति त्वदीय अपकर्षं प्रति त्वदीयञ्च त्वदीयमेव कर्म असाधारणकारणम् इत्यत्र न कोऽपि विशेषः, तत्र न कोऽपि दोषः। तथैव तस्य नियमनं कः करोति? नियमनं नाम कोऽर्थः? कस्य कर्मणः कस्मिन् समये फलम् इति निश्चयः सर्वज्ञेनैव कर्तुं शक्यते। यतः तत्र अव्यवहितोत्तरवर्तिफल जनकानां सामग्रीणां विषये अस्माभिः वक्तुं शक्यते, इदं कृतं उत्तरक्षणे जायते। तथा चेत् तत्र सर्वज्ञनियम्यता नापेक्ष्येत। परन्तु अनेकेषाम् अनेकभवसञ्चितानां कर्मणां दुरितपुण्यपापादिसूनां सङ्कीर्णानाम् अन्तःकरणे विद्यमानानां कदा कथं केन कस्य प्रतिबन्धः कस्य फलोत्पत्तिः इत्येतत् सकलप्राणिषु तदनुसारेण नियमनं कृत्वा जगद्व्यवस्थां कर्तुं सर्वज्ञादृतेन अन्येन न शक्यते इति सर्वज्ञापेक्षा समर्थनीया। तावदेव। तथा च नियामकत्वेन सिद्ध्यत्येव इति। कर्मणोपि नियामकत्वं नाम किं? कर्मणो नियामकत्वं नाम उचितकाले फलदातृत्वमेव, फलप्रयोजकत्वं, तावदेव। अन्यत् किमपि नास्ति, नान्यत् किमपि। एष ह्येव साधुकर्म कारयति तं यमेभ्यो लोकेभ्यो उन्निनीषते, एष ह्येव असाधुकर्म कारयति तं यम् अधो निनीषते इति अस्ति श्रुतिः। एवञ्च अनया श्रुत्या इयं श्रुतिः एतदभिप्रायेण अत्र उदाहृता। सर्वशक्तोपि सः ऊर्ध्वलोकं नेतुम् इच्छतः कृते स्वयमेव ऊर्ध्वलोकं नेतुं न समर्थो भवति कर्म अनपेक्ष्य इति एतत् अनेन ज्ञायते। कारयति, कर्म कारयन् नयति इत्यनेन। तस्मात् कर्मण एव फलजनकत्वं न साक्षात् परमेश्वरस्य, कर्म अनुसारेणैव तस्यापि फलदायित्वम् इत्येतत् निर्णीतं भवति। अनेन वाक्येन लभ्यते। इयं तु शङ्का अवशिष्टा। एवमपि वाक्यं दृष्ट्वा किं प्रतीयते? प्रथमतः सः उन्निनीषते, अनन्तरं तदनुसारेण कर्म कारयति इति खलु प्रतीयते।
तर्हि प्रथमतः सः कुतः उन्निनीषते रागवशात् इति वक्तव्यं। तर्हि रागद्वेषादिमत्वम् आयातम् इति चेत् तत्र उच्यते तस्मिन् अंशे अस्याः श्रुतेः तात्पर्यं नास्ति इत्येव। अनेकैः इत्युक्ते अन्यथा अपि उपपन्नत्वात् रागद्वेषादिमत्वे एव सा श्रुतिः उपपादनीया इति नास्ति। यतः अस्याः श्रुतेः तात्पर्यं कुत्र इति पूर्वमेव वर्णितम्। अस्याः श्रुतेः तात्पर्यं कुत्र इति चेत् कर्म कारयित्वा उन्निनीषते इति कथनद्वारा कर्म विना ऊर्ध्वलोकप्राप्तिर्न भवति इत्येतत् प्रतिपादने एव अस्याः श्रुतेः तात्पर्यम् इत्युक्तत्वात् प्रथमतः उन्निनीषते अनन्तरं कर्म कारयति इत्यस्मिन् अंशे तात्पर्याभावादेव रागद्वेषादिमान् ईश्वरः अनेन वाक्येन न आयाति, न सिद्ध्यति। एकः अंशः। अपरः अंशः उन्निनीषते इति निर्देशस्य प्रकारान्तरेणापि उपयोगो वर्णयितुं शक्यते इति कृत्वा रागद्वेषादिमत्वम् आदाय एव उपपादनीयमिति नास्ति, प्रकारान्तरेणापि तादृशनिर्देशः उपपादयितुं शक्यते इति कृत्वा तत्र तदंशे श्रुतेस्तात्पर्यं नास्ति इति। तत् किमित्युच्यते कर्मकाण्डवाक्येष्वपि स्वर्गकामः, पुत्रकामः, पशुकामः इत्येवं कमिघटिततया निर्देशः। किमर्थम् इत्युक्ते कामनाविषयत्वेन स्वर्गपशुपुत्रादेः फलत्वं सूचयितुं। स्वर्गकामो यजेत इत्युक्ते यागेन स्वर्गं भावयेत् इति वाक्यार्थबोधः वर्णनीयः स्वर्गकामपदे लक्षणया। स्वर्गस्यैव तत्र भाव्यत्वेन अन्वयः, न तु समानपदोपात्तस्यापि यागस्य। तदेव कुतः समानपदोपात्तत्वात् समानपदश्रुतिरस्ति, यागस्यैव भाव्यत्वेन अन्वयो अस्तु इत्युक्ते इष्यमाणत्वेन रूपेण अन्यस्य उपस्थितौ इति वक्तव्यम्। इष्यमाणत्वेन रूपेण अन्यस्य पदार्थस्य उपस्थितौ समानपदोपात्तः अपि यागः भाव्यत्वेन नान्वेति। अयं मीमांसान्यायः, स्वर्गकामाधिकरणन्यायः। एतन्यायम् उपपादयितुं किं कर्तव्यम्? इष्यमाणत्वेन रूपेण तस्य उपस्थितिरपेक्षते स्वर्गादेः। तदर्थं कमिघटिततया निर्देशः। क्वचित् भवति, क्वचित् न भवति, क्वचित् न भवति। इष्यमाणत्वेन उपस्थित्यर्थम् इच्छाविषयतया उपस्थितिरपेक्षते खलु। अन्यथा अन्यदेव किञ्चित् फलं कुतो न कल्प्येत इति। इदं न स्वर्गस्तु इष्यमाणः भवतु। सम्यक् तद् इष्यं लोके एव तस्य इच्छाविषयत्वं लोकसिद्धमस्ति एव, नास्ति इति न। तथापि एकपदश्रुत्या धात्वर्थस्यैव भाव्यत्वे प्रतीयमाने तस्य भाव्यत्वं नास्ति इति निरूपयितुं स्वर्गस्य इष्यमाणत्वमात्रं न पर्याप्तम्, इष्यमाणतया निर्देशः अपेक्षते। अयं न्यायः। इष्यमाणत्वमस्ति, अस्तु तदेव इति न पर्याप्तं। तदपेक्षया एकपदश्रुतिः बलीयसी वर्तते। भाव्याकाङ्क्षायाम् समानपदोपात्तस्य धात्वर्थस्य भाव्यत्वं भवतु इति पूर्वपक्षिणा समर्थनं कृतं। तं पूर्वपक्षं जित्वा तदुपरि बलवत्या युक्त्या सिद्धान्ते कर्तव्ये। किं कर्तव्यं? स्वर्गः मम इष्यते, भोः त्वया बहु किमपि इष्यते, तत्सर्वं फलं भवति वा? पृच्छेत् खलु। त्वया यत्किमपि इष्यते लोके तत्सर्वम् अस्य फलं भवति वा? तावन्मात्रेणापि न शक्यते, पदान्तरेण उपात्तं तत्। पदान्तरेण उपात्तं न, अतः उच्यते पदान्तरेण उपात्तं खलु। समानपदोपात्तस्य प्राबल्यं भवति धात्वर्थस्य। पूर्वपक्षिणा दृढीकृता सा युक्तिः। पदान्तरेणोपात्तस्य स्वर्गस्य प्राबल्यं न भवति इत्युक्तं। तदा उच्यते पदान्तरेणोपात्तस्यापि प्राबल्यं भवति। कुतः इत्युक्ते इष्यमाणतया उपस्थापनं व्यर्थं स्यात्। किमर्थं तं पदार्थम् इष्यमाणतया उपस्थापयति श्रुतिः? एवमेव उपस्थाप्यतां भवदुक्तरीत्या। इष्यते, वस्तुगत्या इष्यते, भाव्यत्वेन अन्वयो भवतु न। इष्यमाणतया बलात् श्रुतिरुपस्थापयति। इष्यमाणतया किमर्थम् उपस्थापयति? इष्यते चेत् इष्यते खलु लोके। किमर्थम् इष्यमाणतया उपस्थापनं व्यर्थं? वैयर्थ्यपरिहाराय किं कर्तव्यं? तस्यैव भाव्यत्वेन अन्वयः इति, अन्यथा तद् व्यर्थं भविष्यति इत्येवम् एतावत्पर्यन्तम् आनीय मीमांसकाः तत् समर्थयन्ति। तद्वदेव अत्रापि उन्निनीषते इत्यत्र उन्निनीषा इच्छाविषयतया तदुपस्थापनेन उन्नयनं फलम् इति ज्ञायते। कर्मणः फलं तद् इति ज्ञायते। एवं पापकर्मणः फलम् अधोनयनं
इति ज्ञायते इति एवं रूपेण तद् अवगन्तव्यम् अयमेव स्वर्गकामाधिकरणन्यायः इत्युक्तं तथा च इत्यत्र तात्पर्यं नास्ति सर्वत्र तत् सर्वम् इदानीम् अतात्पर्यार्थः तदन्यत् तदप्यस्ति सम्यक् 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 एतदर्थमेव अग्रिमा श्रुतिः अस्तु वा उन्निनीषा अनन्तरं कर्मकारणम् वस्तुगत्या तथा तात्पर्यं नास्ति कृत्वा चिन्तया तथा स्वीकारेपि ईश्वरस्य रागद्वेषादिमत्वं न भवति तत्कुतः अग्रिमवाक्यं पुण्यो वै पुण्येन कर्मणा भवति पापः पापेन इति बृहदारण्यकवाक्यम् अस्य अर्थः कः पुण्यः पुण्यवान् पुण्यः इत्युक्ते पुण्यवान् पुण्यवान् कश्चित् कथं भवति पुण्येन कर्मणा भवति अस्य कोऽर्थः व्यर्थं खलु इदं वाक्यं यथा श्रुतं तु व्यर्थं पुण्यवान् एव पुण्यवान् भवति इत्येव खलु उक्तं पुण्यो वै पुण्येन कर्मणा भवति पुण्येन कर्मणा इत्युक्ते पुण्यकर्मकरणेन कश्चन पुण्यवान् भवति पुण्यकर्मकरणेन पुण्यकर्मवान् भवति इति वा इति वा अस्तु अत्र इत्थम् अस्तु तत्र ईषत् लक्षणां स्वीकृत्य व्याख्यानं कृतं तदपेक्षया पश्यन्तु पुण्यकर्मवान् इदानीम् अयं पुण्यकर्मवान् वर्तते कुतः पूर्वतनेन पुण्यकर्मणा इति इदानीं कुतः पुण्यकर्मसु प्रवृत्तिः समीचीनेषु कर्मसु प्रवृत्तिः इत्युक्ते पूर्वपुण्येन एवञ्च पूर्वपुण्यमादाय ईश्वरः तं नूतने पुण्ये प्रवर्तयति तदादाय पुनः अन्यस्मिन् पुण्ये प्रवर्तयति इत्येवं पूर्वकर्मानुसारेणैव सद्वासनां दत्वा पुण्ये प्रवर्तयति सद्वासनां दत्वा नाम तदीयकर्मणः एव फलम् उचिते काले संयोज्य तं प्रवर्तयति इत्येवम् एवम् इति वा योजयितुं शक्यते अकृतपुण्यः एवं तदेव तदर्थमपि एकं पुण्यमपेक्षते इत्युच्यते खलु स एव विषयः स्मृतिरपि प्राणिकर्म विशेषापेक्षम् एव ईश्वरस्य अनुगृहीतृत्वं निगृहीतृत्वं च दर्शयति स्मृतिरपि एवमेव दर्शयति ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहम् इति मम भारो नास्ति ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहम् इत्येवं जातीयका एतत् जातम् अस्तु इदं समापयामः अग्रे अधिकरणमद्य समापनीयं न कर्माविभागादिति चेन्न अनादित्वात् अयं सामान्यप्रश्नः पुनः अत्र कर्मानुसारेण उन्नयति इत्युक्तं कथम् आद्यं कर्म कथमिति अनादित्वम् इति उक्त्वा समाधानं वक्तव्यं खलु तत् समाधानं वक्तुमेव इदानीं कर्म अपेक्ष्य तदपि पूर्वकर्म अपेक्ष्य तर्हि आरम्भकाले कर्मैव नास्ति तदानीं किम् आदाय ईश्वरः वैचित्र्यं कृतवान् इत्युक्ते आद्यं कर्म इत्येव नास्ति संसारस्य अनादित्वादिति वक्तव्यं खलु तदर्थं सूत्रं न कर्माविभागादिति चेन्न अनादित्वात् सदैव सौम्येदमग्र आसीदेकमेवाद्वितीयम् इति प्राक् सृष्टेः अविभागात् सूत्रव्याख्यानं न कर्माविभागात् न इति पूर्वपक्षः प्राक् सृष्टेः कर्मणः विभाग एव नास्ति कर्मैव नास्ति इति अभिप्रायेण पृच्छति प्राक् सृष्टेः अविभागावधारणात् सदैव सौम्येदमग्र आसीत् अन्यत् किमपि ततः पूर्वं नासीत् इति खलु उच्यते इति श्रुत्वा कस्यचित् शङ्का भवति कर्मापि नासीत् इति तर्हि अविभागात् नास्ति कर्म यदपेक्ष्य विषमा सृष्टिः स्यात् सृष्टि उत्तरकालं हि शरीरादिविभागापेक्षं कर्म कर्मापेक्षस्य शरीरादिविभागः इतरेतराश्रयत्वं प्रसज्येत अन्योन्याश्रयः स्यात् शरीराद्यपेक्षं कर्म कर्माद्यपेक्षं च शरीरम् इत्यन्योन्याश्रयः स्यात् अतः विभागाद् ऊर्ध्वं कर्मापेक्षः ईश्वरः प्रवर्ततां नाम विभाग अनन्तरं भवतु ततः प्राक् कथं प्राग् विभागात् वैचित्र्य निमित्तस्य कर्मणः अभावात् तुल्य इव आद्या सृष्टिः प्राप्नोति आद्या सृष्टिः
विषमा न स्यात् आद्या सृष्टिः तुल्या एव तुल्या स्यात् विषमा न स्यात् इत्यस्तु एवं कल्पने क्रियमाणे सम्यक् न जातं यतोहि आद्या सृष्टिः यदि तुल्या भवति ततः परं वैषम्ये किं कारणम् आद्या सृष्टिः यदि तुल्या स्यात् तर्हि ततः परं वैषम्ये किं कारणमिति वक्तव्यं तुल्यैः तुल्यवदेव वर्तितव्यं खलु तुल्यवासनैः तुल्यशरीरैः तुल्यकर्मभिः जनैः तुल्यवदेव भवितव्यं मध्ये कथं वैषम्यम् आगतम् इत्युक्ते इदमपि न सम्यक् न भवति तस्मात् कथं परिहर्तव्यं नैष दोषः अनादित्वात् संसारस्य भवेदेष दोषो यद्यादिमान् संसारस्य अनादौ तु संसारे बीजाङ्कुरवद् हेतुहेतुमद्भावेन कर्मण सर्गवैषम्यस्य च प्रवृत्तिर्न विरुध्यते हेतुहेतुमद्भावेन पूर्वकर्म उत्तरकर्मणः हेतुः उत्तरकर्म पश्चात्तनस्य कर्मणः हेतुः इति पूर्वं कर्म अपेक्षया इति एवञ्च सदैव अवश्यं मायात्मना तिष्ठति सुष्टिकाले एवञ्च सदैव इत्युच्यमानेपि मायोपहितं सद इत्येव अर्थः मायायाः पारमार्थिकत्वाद अभावात् सदैव इति अवधारणम् एकमेव अद्वितीयम् इत्यपि अवधारणम् एकमेव अद्वितीयम् इति इदानीं यथा कथं व्याख्यातव्यम् इदानीम् एकमेव नास्ति वा इत्युक्ते अस्ति नामरूपाभ्यां व्याकृतत्वेपि अद्वितीयत्वभङ्गो जातो वा पारमार्थिकत्वाभावात् इदमेव सृष्टेः प्रागपि समाधानं भविष्यति तावदेव कथं पुनरवगम्यते अनादिरेष संसारः इति अनादित्वं किं स्वयैव कल्प्यते वा न उपपद्यते चाप्युपलभ्यते च इति उपपत्तिरस्ति उपपत्तिवशात् कल्प्यते इत्युक्ते उपपत्तिरपि न उपपत्तिवशादपि संसारस्य अनादित्वं नैव कल्पयितुं शक्यते इति अग्रे एकस्मिन् अधिकरणे निरूपयिष्यते अतः उपलभ्यते च इति सङ्गृहीतं श्रुतिरपि उपलभ्यते संसारस्य अनादित्वे श्रुतिरप्यस्ति केवलम् उपपत्तिमात्रेण कल्प्यते इति न तावदेव इदं संसारस्य आरम्भो निरूपयितुं शक्यते खलु भवता एवं वक्तव्यम् आद्यस्य संसारस्य आरम्भो निरूपयितुं न शक्यते तस्मात् अनादित्वं प्रवाहतः अनादित्वमेव संसारस्य अनादित्वं नाम स्वरूपेण अनादित्वं नाम स्वरूपेण अनादित्वं न यतोहि संसारो नाम कश्चन एकः पदार्थो न दृश्यं जगदेव खलु तत् एकैकं वस्तु उत्पत्तिविनाशशाली उपपद्यते च संसारस्य अनादित्वम् आदिमत्वे हि संसारस्य अकस्मात् उद्भूतेर्मुक्तानामपि पुनः संसारोद्भूतिप्रसङ्गः यदि आदिमत्वं संसारस्य उच्यते नाम सर्वादौ कश्चन संसारः अकस्मात् उत्पन्नः इति सर्वादौ कश्चन संसारः अकस्मात् उत्पन्नः तर्हि कारणं विनापि इदं सर्वम् उत्पत्तुम् अर्हति तर्हि संसारकारणाभावेपि संसारबन्धस्तु सम्भाव्यते तर्हि मुक्तस्यापि संसारः न वारयितुं शक्येत मुक्तस्तु किं वदेत् मम तु वासना नास्ति कर्म नास्ति इति मास्तु तथापि संसारो भवति इत्युक्ते मुक्तेनापि संसारभङ्गः संसारप्रवेशः कर्तव्यः स्यात् इति मुक्तानामपि पुनः संसारोद्भूतिप्रसङ्गः अकृताभ्यागमप्रसङ्गश्च अकृताभ्यागमोऽपि स्यात् एवम् इदम् अकृताभ्यागमः इति अन्यः यद् न कृतं तस्य फलं भुज्यते इति स्यात् खलु तदेव सुखदुःखादिवैषम्यस्य निर्निमित्तत्वात् सुखदुःखादिवैषम्ये किमपि निमित्तं नास्ति न च ईश्वरः वैषम्यहेतुः इत्युक्तम् ईश्वरस्तु वैषम्यहेतुर्न इत्युक्तं किन्तु कर्मैव वैषम्यहेतुः न च अविद्या केवला वैषम्यस्य कारणम् एकरूपत्वात् अविद्यैव वैषम्यस्य कारणम् इत्युच्यतां न अविद्यापि यदि कर्मनिरपेक्षा स्यात् तर्हि एकरूपैव कर्मसापेक्षत्वादेव अविद्यायाः अपि वैचित्र्यं कल्पनीयं तत्र अनेकशक्तिमत्वम् इत्येतावन्मात्रेण तत्तद्व्यक्तिषु प्रतीयमानस्य वैचित्र्यस्य अविद्या निमित्तम् इति न भवति केवला अविद्या केवला अविद्या तत्तत् प्राणिषु जायमानस्य वैचित्र्यस्य स्वतन्त्रतया निमित्तं न भवितुमर्हति अतः एकरूपत्वात् रागादिक्लेश वासनाक्षिप्तकर्मापेक्षा तु अविद्याश्रय वैषम्यकरी स्यात्
अविद्यापि कदा वैषम्यकरी कर्मापेक्षा एव रागादिक्लेशवासनाक्षिप्तकर्मापेक्षा एवं खलु अविद्या वर्तते एका एव अविद्या बहूनां स्यात् परन्तु अन्यमन्यं भ्रमं जनयति अविद्या पश्यन्तु कश्चित् पुरतः विद्यमानपदार्थः कः इति न ज्ञायते मयापि न ज्ञायते भवतापि न ज्ञायते तर्हि उभयोरपि अविद्या तुल्या परन्तु भवतः संस्कारः अन्यादृशो वर्तते भवतः अन्यो भ्रमः मम अन्यो भ्रमः एवम् एतत् सर्वं किं कृतम् इत्युक्ते तदीयवासनादि संस्कारादिकृतम् इति वक्तव्यं लोकदृष्टान्तः मया उच्यते तस्मात् अविद्यायाः एकरूपत्वेपि विचित्रभ्रमहेतुत्वं कथं तदीयवासना वशेनैव तद्वदत्र योजनीयम् इति न च कर्म अन्तरेण शरीरं सम्भवति न च शरीरमन्तरेण कर्म सम्भवति इति इतरेतराश्रयत्वप्रसङ्गः पूर्वोक्तरीत्या इतरेतराश्रयत्वमेव स्यात् आश्रयत्वमेव स्यात् न न तथा न इति कृत्वा इतरेतराश्रयत्वं स्यात् अनादित्वे तु बीजाङ्कुरन्यायेन उपपत्तेर्न कश्चित् दोषो भवति अनादित्वे क्लेशो नास्ति पूर्वम् अपेक्ष्य उत्तरं प्रवर्तते इत्युक्ते दोषो नास्ति उपलभ्यते च संसारस्य अनादित्वं श्रुतिस्मृत्योः श्रुतौ तावत् अनेन जीवेनात्मना इति सर्गप्रमुखे शारीरमात्मानं जीवशब्देन प्राणधारणनिमित्तेन अभिलपन् अनादिसंसार इति दर्शयति इयं नूतना युक्तिः संसारस्य अनादित्वे सूर्याचन्द्रमसौ धाता यथा पूर्वमकल्पयते इति अस्माभिः ज्ञायते तद् दीपिकायामपि आगतम् इयमपि अन्या युक्तिरुच्यते अन्या एका श्रुतार्थापत्तिरुच्यते अनेन जीवेन आत्मना अनुप्रविश्य इति श्रुतिर्निर्दिशति जीवेन आत्मना जीवभावेन इति तर्हि जीवभावः इति किञ्चित् अस्ति इति ज्ञायते कोऽयं जीवभावो नाम प्राणधारणम् इति वक्तव्यं तर्हि प्राणधारणम् इतः पूर्वं कस्यापि न अभूदेव अस्मिन् संसारे इत्युक्ते प्राणधारणम् अत्यन्तम् अप्रसिद्धम् एवं खलु तर्हि जीवेन आत्मना इति कथं श्रुतिर्निर्दिशति इत्युक्ते पूर्वतनसृष्टौ प्राणधारणवन्तः अनेके आसन् इदानीमपि तर्हि अग्रे प्राणधारणवन्तो भविष्यन्ति इति पूर्वतनसिद्धं प्राणधारणवत्वं जीवस्य आदाय जीवेन इति निर्दिशति इति अन्यथा अयं निर्देशः अनुपपन्नः स्यात् तत्र इतः परं प्राणधारणवान् अयं भविष्यतीत्यालोच्य निर्देशः इत्यपि सम्भवति तथापि अतीतम् आदाय निर्देशः उचिततरः भविष्यत् स्वरूपमादाय निर्देशापेक्षया अतीतम् आदाय निर्देशः उचिततरः इत्यस्ति तदेव अनेन जीवेन आत्मना तदेव एवम् अस्ति यदि आगत्य कदाचित् भविष्यद्दशाम् आदायापि निर्देशास्तु भवन्ति परन्तु अगत्य एव इति वक्तव्यं यथा गृहस्थः सदृशीं भार्यां विन्देत् इति धर्मसूत्रं गृहस्थः सदृशीं भार्यां विन्देत् इति कोऽर्थः भार्यां यः विन्देत् यः एतावत्पर्यन्तं भार्यां न प्राप्तवान् सः खलु उपदेष्टव्यः सः कथं गृहस्थः यथाश्रुतार्थग्रहणे गृहस्थः सन्नपि पुनः सदृशीं भार्यां विन्देदेव इति नियमविधिः आयाति तर्हि अनन्तभार्याग्रहणापत्तिः इति यथाशक्तिभार्याग्रहणापत्तिर्वा एतत् सर्वम् अविवक्षितं तस्मात् गृहस्थं भवितुमिच्छुः इति तर्हि गृहस्थत्वम् इदानीं सः गृहस्थो न भविष्यद्दशाम् आदाय गृहस्थः इति निर्देशः इति एवं योजयितुं शक्यते अत्र तु तथा किमर्थं योजनीयम् इति कृत्वा गतकल्पीयं प्राणित्वमादाय प्राणधारणवत्वमादाय जीव इति निर्देशः इति वक्तव्यं ज्ञायते तदेव अनेन जीवेन इत्युक्ते जीवः इति कश्चित् सिद्ध इव निर्दिश्यते कथं सिद्धः तदेव बुद्धिस्तत्त्वं वक्तव्यं चेत् पूर्वं तस्य उपस्थितिरपेक्षते गतकल्पीयम् एवं यतोहि किं भवति इदं वाक्यम् ईश्वरसङ्कल्पस्य अनुवादकं वर्तते ईश्वरसङ्कल्पम् अभिनीय प्रदर्शयति इति वक्तव्यं
अहम् एवं करिष्यामि इति। तर्हि ईश्वरस्य बुद्धिं प्रविश्य अस्माभिः वाक्यस्य तात्पर्यम् आलोचनीयम्। ईश्वरः कथं सङ्कल्पयति? अनेन जीवेन आत्मना अनुप्रविश्याहं नामरूपे व्याकरवाणी इति ईश्वरः चिन्तयति इति वक्तव्यम्। ईश्वरः कथम् एवं चिन्तयति इत्युक्ते ईश्वरबुद्धिस्तम् आदाय वक्तव्यम्। ईश्वरबुद्धौ कथं प्राणी प्रविष्टः इत्युक्ते गतकल्पीयः इति तथा। यतः ईश्वरस्य सङ्कल्पं खलु अनुवदति, तस्मात् ईश्वरः सः स्वयं गतकल्पे जीवभावेन स्थितवान्। अनेकानि शरीराणि प्रविश्य जीवभावेन स्थितवान् अस्ति। तत् स्मृत्वा सः वदति इतिवत् श्रुतिः इति छायया इयं श्रुतिः प्रवर्तते इति वक्तव्यं। तदा एव तत्र स्वारस्यं लभ्यते। तदर्थं किं भवति? गतकल्पीयम् अपि प्राणधारणं किञ्चित् ज्ञायते, तर्हि कल्पान्तरं सिद्ध्यति इत्याशयः। एवं व्याख्यातव्यम्। अनेन जीवेन इति सर्गप्रमुखे, सर्गारम्भे इत्यर्थः। सर्गारम्भे शारीरम् आत्मानं जीवशब्देन प्राणधारणनिमित्तेन अभिलपन् जीव अनादिः संसार इति दर्शयति। आदिमत्वे तु प्राग अनवधारितप्राणः सन् कथं प्राणधारणनिमित्तेन जीवशब्देन सर्गप्रमुखे अभिलप्येत? ईश्वरः कथम् एवम् अभिलापं कुर्यात्? ईश्वरस्य खलु अयम् अभिलापः इति। न च धारयिष्यति इत्यतः अभिलप्येत। मया उक्तं धारयिष्यति, अग्रे धारयिष्यति खलु, तदादाय ईश्वरः भविष्यन्तीं दशां मनसि आदाय एवं वदति ईश्वरः इत्यस्तु। इति चेत् अनागताधिसम्बन्धात् अतीतः सम्बन्धो बलवान् भवति। न्यायः अयं न्यायः। अनागतमादाय निर्देशापेक्षया अतीतमादाय निर्देशस्तु बलवान् भवति। अभिनिष्पन्नत्वात् तदेव बुद्धिस्थम् इति। एवञ्च ईश्वरस्य बुद्धिस्थम् इति गतकल्पीयसंसारः। गतकल्पे अपि मया एवं जीवभावेन स्थितमस्ति, तथैव करिष्यामि इति। सूर्याचन्द्रमसौ धाता यथा पूर्वमकल्पयत् इति च मन्त्रवर्णः पूर्वकल्पसद्भावं दर्शयति। कुतः? यथाकल्पत्वं नाम किं? गतकल्पमादाय उपपादयितुं न शक्यते। यथाकल्पपदार्थः कल्पान्तरमादाय उपपादयितुं न शक्यते इति। स्मृतावपि अनादित्वं संसारस्य उपलभ्यते। न रूपमस्येह तथोपलभ्यते नान्तो न जातिर्न च सम्प्रतिष्ठा इति। न अन्तः न च आदिः, आदिरपि नास्ति अन्तोऽपि नास्ति इति उच्यते। पुराणे च अतीतानाम् अनागतानां च कल्पानां न परिमाणमस्ति इति स्थापितम्। अत्र शङ्का भवति, आदिर्नास्ति अन्तो नास्ति इत्युच्यते चेत् संसारस्य ज्ञानेनापि उच्छेद्यत्वं नास्ति इत्यर्थो वा? तथा न, ज्ञानातिरिक्तसाधनेन उच्छेद्यत्वं नास्ति। वाक्यस्य तु तात्पर्यं कुत्र इत्युक्ते कति संसाराः अत्र प्रवृत्ताः इत्यस्य गणना कर्तुं न शक्यते। असङ्ख्येयत्वाभिप्रायेण इदं वाक्यं योजनीयमिति सूचितं। पुराणे च अतीत अनागतानां च कल्पानां न परिमाणमस्ति, इयत्ता निर्धारयितुं न शक्यते इति अभिप्रायः इति स्थापितम् इति। सर्वधर्मोपपत्तेश्च इति यद्यपि अधिकरणान्तरम् इदं, परन्तु अस्यैव शेषवदस्ति। अत्र तावदेव अत्र अस्यैव शेषः इति न, सर्वस्यापि समाप्तस्य अधिकरणस्य उपसंहाररूपम् अधिकरणं सर्वधर्मोपपत्तेश्च इति। चेतनं ब्रह्म जगतः कारणं प्रकृतिश्च इत्यस्मिन् अवधारिते वेदार्थे परैरुपक्षिप्तान् विलक्षणत्वादीन् दोषान् पर्यहारिषीद् आचार्यः पर्यहारिषीत् परिहृतवान्। इदानीं परपक्ष प्रतिषेधप्रधानं प्रकरणं प्रारिप्समानः अग्रे द्वितीयाध्याये परमतखण्डनाय एकः पादः प्रवर्तिष्यते। तर्हि तदेव इदानीं प्रारब्धव्यमस्ति। तर्हि किं कर्तव्यं? परैः आक्षिप्ताः ये दोषाः ते परिहृताः, तावन्मात्रेण न पर्याप्तम्। इदानीं परपक्षप्रतिषेधप्रधानं प्रकरणं नाम अग्रिमं पादं प्रारिप्समानः स्वपक्षपरिग्रहप्रधानं प्रकरणम् उपसंहरति। स्वपक्षपरिग्रहप्रधानं स्वपक्षे एते दोषाः न भवन्ति इति एतावत्पर्यन्तं प्रतिपादितं खलु, तस्य उपसंहारं करोति। यस्माद् अस्मिन् ब्रह्मणि
कारणे ब्रह्मणि कारणे परिगृह्यमाणे प्रदर्शितेन प्रकारेण सर्वे कारणधर्माः उपपद्यन्ते सर्वज्ञं सर्वशक्ति महामायञ्च ब्रह्म इति। पश्यन्तु, जगत्कारणत्वनिरूपणाय प्रतिबन्धकीभूता ये तर्कास्ते सर्वे परिहृताः। तावन्मात्रेण ब्रह्म जगत्कारणमित्यायादि वा? यतोहि श्रुत्या उक्तं तदस्तु, श्रुत्या उक्तत्वेपि जगत्कारणत्वनिरूपणाय ब्रह्मणि अपेक्षितानि यानि सामर्थ्यानि तानि भवन्ति वा न वा? न भवन्ति इति पूर्वपक्षं कृत्वा भवन्ति इति सिद्धान्तं कर्तव्यः। एतदर्थम् एकं लघु अधिकरणम्। एवञ्च अधिकरणस्य किञ्चित् कृत्यमस्ति। यद्यपि परेण उद्भाविताः दोषाः भवता परिहृताः, ते सर्वे तर्काः वस्तुगत्या नियततर्काः न भवन्ति, क्वचित् दर्शनमात्रेण भवता आक्षिप्ताः, अन्यत्र तेषां व्यभिचारोऽप्यस्ति। तस्मात् श्रुत्युक्तं जगत्कारणत्वं ब्रह्मणः स्थिरीभवति इत्युक्तं। तदानीं प्रष्टव्यं, न तावता स्थिरीभवति। यतोहि ते विपरीततर्काः परिहृताः, परन्तु अनुकूलतर्काः अपि अपेक्ष्यन्ते। यतोहि जगत्कारणत्वाय ब्रह्मणि अपेक्षिताः योग्यताः सामर्थ्यानि, ब्रह्मणि अपेक्षितसामर्थ्यं ब्रह्मणः अस्ति वा इत्युक्ते तन्नास्ति इति कयाचित् युक्त्या अत्र पूर्वपक्षः कर्तव्यः। अस्ति इति पुनः, यद्यपि पूर्वमेव बहुवारम् उक्तं, परन्तु तत् समर्थनीयमिति एतदर्थम् एकम् अधिकरणं। तत्र अधिकरणरचनाविशेषेण विस्तरेण नोच्यते। किमर्थं नोच्यते इत्युक्ते तत्र अविद्याकृतं खलु सामर्थ्यं वक्तव्यम्, अन्यत् किमपि नास्ति। सिद्धान्तिना विचित्रशक्तिमती अविद्या अस्य उपाधिर्वर्तते, तस्मात् अपेक्षितं सर्वं सामर्थ्यं तस्य भविष्यति इत्येतावदेव सिद्धान्तिना वक्तव्यमस्ति। तर्हि तस्य प्रतिपक्षत्वेन यः पूर्वपक्षः आनेतव्यः सः अत्यन्तं प्रबलः पूर्वपक्षो न भवति इति कृत्वा तत्र विस्तरेण विचारो न क्रियते तावदेव। अधिकरणस्य स्वरूपं किम् इति पृष्टे इत्थमेव। सर्वधर्मोपपत्तेश्च, सर्वधर्मोपपत्तेः जगत्कारणत्वाय अपेक्षितानां सर्वसामर्थ्यानां ब्रह्मणि सम्भवात् इत्येव। सर्वधर्मोपपत्तेः दर्शनमात्रेण झटिति ब्रह्मणः निर्गुणत्वं भज्यते इत्यादि कोलाहलो न कर्तव्यः, तस्य अत्र प्रसङ्गः एव नास्ति। जगत्कारणत्वाय अपेक्षिताः ये धर्माः ते काल्पनिका एव, अविद्याकृताः, ते सर्वे उपपादयितुम् अस्माभिः शक्यन्ते। तर्हि न शक्यन्ते इति पूर्वपक्षः कर्तव्यः, शक्यन्ते इति समाधानं वक्तव्यम्। एतदर्थम् एकम् अधिकरणं। यस्मादस्मिन् ब्रह्मणि कारणे परिगृह्यमाणे प्रदर्शितेन प्रकारेण सर्वे कारणधर्माः उपपद्यन्ते सर्वज्ञं सर्वशक्तिमहामायञ्च ब्रह्म इति। तस्मात् अनतिशङ्कनीयमिदम् औपनिषदं दर्शनमिति। एकः अंशः मया विस्मृतः, तदपि पूर्वाधिकरणस्य, तमुक्त्वा समापयामि। वैषम्यं परिहृतम् उक्तया रीत्या पूर्वाधिकरणे। विषमां सृष्टिं निर्मिमाणस्य ईश्वरस्य कथं तत् इत्युक्ते सृष्टेस्तु वैषम्ये कारणं कर्म इव इति। नैर्घृण्यं परिहृतं वा इति प्रष्टव्यं। नैर्घृण्यं नाम कांश्चित् दुःखभाजः करोति इत्यत्र यत् नैर्घृण्यं तत् परिहृतं, परन्तु अन्यदेकं नैर्घृण्यं पृष्टं सर्वान् युगपदेव प्रलयकाले उपसंहरति इति पृष्टं खलु। एतत् परिहृतं वा इत्युक्ते तत् साक्षात् भाष्यकारेण नोक्तं, परन्तु तद् योजनीयं, तस्य परिहाराय उपायः स्वयमेव वक्तव्यः अस्माभिः। तत्र उक्ता युक्तिः न सङ्गच्छते इति अधिकाक्षेपः सम्भवति। यतोहि सृष्टेः कर्मनिमित्तत्वेपि प्रलयस्य कर्मनिमित्तत्वं नास्ति। आम्, तर्हि भोगोपरमः खलु निमित्तं, भोगार्थं यत् कर्म तस्य उपरमः खलु निमित्तं, न तु कर्मैव। सत्यं सत्यम्, अत एव विशिष्य नोक्तं भाष्यकारैरुक्ते स्वयमेव चिन्तनीयमिति। कर्मसापेक्षत्वम् इति न, कर्मोपरमसापेक्षत्वम् इति वक्तव्यं। प्रलयस्तु न कर्मसापेक्षः, सुषुप्तिरपि न कर्मसापेक्षा। सुषुप्त्यर्थमदृष्टम् इति किञ्चित् अदृष्टं नास्ति, प्रलयार्थमदृष्टमिति नास्ति। अतः कर्मसापेक्षत्वादिति यदुक्तं तत् कर्मोपरमसापेक्षत्वात् इत्यस्य उपलक्षणं। कर्मोपरमम् अपेक्ष्य प्रलयं करोति, कर्म अपेक्ष्य सृष्टिं करोति इति वक्तव्यं।
इति अवगतं खलु अतः वैषम्यनिर्घृण्ये न सापेक्षत्वात् कर्मसापेक्षत्वात् कर्मोपरमसापेक्षत्वाच्च इति द्वयं योजनीयं तदेव सूचितं तावत् सृष्टिस्तु कर्माधीनैव इति कथनेन प्रलयस्तु कर्मोपरमाधीनः इति लभ्यते खलु सूचितं तावदेव इति श्रीगोविन्दभगवत्पाद पूज्यपाद भगवत्पूज्यपादकृतौ शारीरकमीमांसाभाष्ये द्वितीयाध्यायस्य प्रथमः पादः समाप्तः।